अष्टाक्षरश्रीराममन्त्रस्तोत्रम् स सर्वं सिद्धिमासा ध्याह्यन्ते रामप्रदं व्रजेत् चिन्तये चेतसा नित्यं श्रीरामः शरणं मम विश्वस्य चात्मनो नित्यं पारतन्त्र्यं विचिन्त्य च चिन्तये चेतसान्नित्यं श्रीरामः शरणं मम अचिन्त्योऽपि शरीरादे स्वातन्त्रेणैव विद्यते चिन्तये चेतसानित्यं श्रीरामः शरणं मम आत्माधारं स्वतन्त्रं च सर्वशक्तिं विचिन्त्य च चिन्तये चेत सा श्रीरामः शरणं मम नित्यात्मगुणसंयुक्तो नित्यात्मतनुमण्डितः नित्यात्मकेलिनिरतः श्रीरामः शरणं मम गुणलीलास्वरूपैश्चामितिर्यस्य न विद्यते अतो वाङ्मनसा वेद्यः श्रीरामः शरणं मम कर्ता सर्वस्य जगतो भर्ता सर्वस्य सर्वगः आहर्ता कार्यजातस्य श्रीरामः शरणं मम वासुदेवादिमूर्तीनां चतुर्णां कारणं परम् चतुर्विंशतिमूर्तीनां श्रीरामः शरणं मम नित्यमुक्तजनैर्जुष्टो निविष्टः परमे पदे पदं परमभक्तानां श्रीरामः शरणं मम महदादिस्वरूपेण संस्थितः प्राकृते पदे ब्रह्मादिदेवरूपैश्च श्रीरामः शरणं मम मन्वादिनृपरूपेण श्रुतिमार्गं बिभर्ति यः यः प्राकृतस्वरूपेण श्रीरामः शरणं मम ऋषिरूपेण यो देवो वन्यवृत्तिमपालयत् योऽन्तरात्मा च सर्वेषां श्रीरामः शरणं मम योऽसौ सर्वतनुः सर्वः सनातनः आस्तिता सर्वभावेषु श्रीरामः शरणं मम बहिर्मत्स्यादिरूपेण सद्धर्ममनुपालयन् परिपाति जना दीनान् श्रीरामः शरणं मम यश्चात्मानं पृथक्कृत्या भावेन पुरुषोत्तमः अर्चायामास्तितो देवः श्रीरामः शरणं मम चावताररूपेणा दर्शनस्पर्शनादिभिः दीनानुद्धरते योऽसौ श्रीरामः शरणं मम कौसल्या जानकी जानकीकण्ठभूषणः मुक्ताफलसमो योऽसौ श्रीरामः शरणं मम ताटकागतिदायकः हल्यासापश मनः श्रीरामः शरणं मम पिनाकभञ्जनः श्रीमान् प्रेमपालकः जामदाज्ञप्रतापज्ञः श्रीरामः शरणं मम राज्याभिषेकसंहृष्टः कैकेयीवचनात्पुनः पितृदत्तवनक्रीडा श्रीरामः शरणं मम जटाचीरधरोधन्वि जानकी लक्ष्मणान्वितः चित्रकूटकृतावासः श्रीरामः शरणं मम पञ्चवटी लीलासञ्जातपरमोत्सवः दण्डकारण्यसञ्चारी श्रीरामः शरणं मम करदूषणविच्छेदी दुष्टराक्षसभञ्जनः हृतसूर्पणकाशोभः श्रीरामः शरणं मम मा। मायामृगविभेत्ता चा हृतसीतानुतापकृत् जानकीविरहाक्रोसि श्रीरामः शरणं मम लक्ष्मणानुचरो धन्वीलोकयात्राविडम्बकृत् पम्पातीरकृतान्वेषः श्रीरामः शरणं मम जटायुगतिदाता चाकबन्धगतिदायकः हनुमत्कृतसाहित्या श्रीरामः मम सुग्रीवराजदः श्रीसोवालिनिग्रहकारकः अङ्गदास्वासनकरः श्रीरामः शरणं मम सीतान्वेषणनिर्मुक्ता हनुमत्प्रमुखाव्रजः मुत्राणि निवेशितबलः श्रीरामः शरणं मम हेलोत्तरितपादोदिर्बलनिर्दूतराक्षसः लङ्कादाहकरोदीरः श्रीरामः शरणं मम रोषसम्बद्धपादोधिर्लङ्का प्रासाद रोदकः अनादिप्रभेत्ता च श्रीरामः शरणं ममा जनकीजीवनत्राता विभीषणसमृद्धितः पुष्पकारोहनासक्तः श्रीरामः शरणं ममा राजसिंहासनारूढः कौसल्यानन्दवर्दनः नाम नामनिर्दूतनिरयः श्रीरामः शरणं मम यज्ञकर्ता यज्ञभोक्ता यज्ञभर्ता महेश्वरः अयोध्या मुक्तिदः सहस्ता श्रीरामः शरणं मम प्रपटेद्यः शुभं स्तोत्रं मुच्येत भवबन्धनात् मन्त्रश्चाष्टाक्षरो देवः श्रीरामः शरणं मम प्रपन्नः सर्वधर्मे मामेकं शरणं गतः पटेन्निदं मम स्तोत्रम् उच्यते भवबन्धनात् इति बृहत् तर्गता अष्टाक्षर श्रीराम मन्त्रस्तोत्रम् सम्पूर्णम्